निमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकम् सोऽभिक्षेपमवाप्नोति सततम् जाप्य तत्परः सिद्ध्यन्तुच्चादनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवि स्तोत्रमात्रेण सिध्यति न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिध्येत सर्वमुच्चाटनादिकम् समग्रान्यपि सिद्ध्यन्ति लोकशङ्कामि माम् हरः कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम् स्तोत्रम् वैचण्डिकायास्तु तच्च गुप्तम् चकारसः समाप्तिर्नट पुण्यस्य ताम् यथावन्नियन्त्रणा सोऽभिक्षेममवाप्नोति सर्वमेवम् न संशयः कृष्णायाम् वा चतुर्दश्यामष्टम्याम् वा समाहितः ददाति प्रतिगण्वाति नान्यथैषा प्रसीदति इत्थम् रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलाम् विधायैनाम् नित्यम् जपति संस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयम् क्वापीह जायते नापमृत्युमशय्याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारब्ध कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदम् प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वम् दुःप्रसादेन तेन जाप्यमिदम् शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समाज्ञापि ततः प्रारब्धमेव तत्